श्रीकूष्माण्डाय स्तोत्रम्। ॐ देवी कूष्माण्डायै नमः। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम् अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम् आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम् अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम् आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम् अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम् आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु। सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम्। अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम्। आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां। कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम्। अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम्। आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां। कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम्। अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम्। आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां। कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः। यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम्। अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम्। आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां। कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम्। अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम्। आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां। कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम्। अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम्। आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां। कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम्। अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम्। आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां। कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। प्रणमामि कूष्माण्डां विश्वस्य जननीं शुभाम्। अष्टसिद्धिप्रदां देवीं ब्रह्माण्डस्य कारणम्। आद्यशक्त्यां स्थिता देवी त्वं हि शक्तिप्रदायिनी। तव हास्येन सम्भूतो ब्रह्माण्डो हि चराचरः। अष्टभुजां सदा वन्दे नानास्त्रैर्विभूषितां। कमण्डलुर्धरा हस्ते कमलं वरदायिनी। सिंहारूढा त्वं हि देवी सिंहनादेन गर्जिता। नाशयन्ति सदा पापान् शत्रुभ्यो रक्षिका भवेत्। आरोग्यं देहि मे मातः यशः कीर्तिं च सर्वदा। धनं धान्यं समृद्धं च सर्वं देहि कृपां कुरु। रोगशोकादिदारिद्र्यं नश्यन्तां तव दर्शनात्। सङ्कटानां च नाशोऽस्तु सर्वदा जयदायिनी। विद्यां देहि मतिं देहि देहि वाञ्छितं वरं। तव चरणौ नमामि त्वं कूष्माण्डे शुभकारिणी। यः पठे स्तोत्रमेतद्धि भक्तिभावेन मानवः। कूष्माण्डा कृपा तस्य भवेद्धि सर्वसिद्धिदा। श्रीकूष्माण्डा स्तोत्रं श्रीकूष्माण्डा देव्यार्पणमस्तु।